पूजान्नमत्पजामि परिमलधूपमाग्रापयामि वनस्पतिर्भवेद्दिव्यैर्नानागन्धैः सुसंयुतः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् साध्यमेकान्ति संयुक्तं पन्थिना योजितं त्रियं गृहाणमङ्गलं दीपं त्रैलोक्यं त्रिमिरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद्घोरातिं यज्ज्योतिर्नमोऽस्तुते प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरम् आचमनीयो धूर्पयामि प्रोक्ष्यापरिहित्या नारिकेलशकलान् निवेदयामि प्राणापानं यानोदानसमानाय स्वाहा मध्ये मध्ये पानीयोऽस्तो पादो वृक्षाणयानुद्धाचमनीयो धूर्पयामि मनोन्मनाय नमः ताम्बूलो धूर्पयामि ताम्बूलचर्वणानन्तरो आचमनीयो समर्पयामि मङ्गलनीराजनदीपौ ओम सम्राजं च विराजं च विश्वेर्याचनो गृहे लक्ष्मीराष्ट्रश्च या मुखे तजामासगं सृजामसि हिरण्यपात्रमधो पूर्णन्तरादि मधं जाधामीति एकधा ब्रह्मण उपहरति एकदैव यजमानायुस्तेजो दधाति नीराजनं दर्शयामि नीराजनानन्तरम् आचमनीयं समर्पयामि नमस्करोमि जय श्रीमद्रमण गोविंदो हरि ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద ప్రణాం భవనశ్రయస్వదర దేవగోధమితారమభిమాదిశాః ఇమం యజ్ఞమస్మినో బృహస్పతిర్ దేవాపాన్తు యజమానన్యర్థాత్ భాస్కరాయ విద్మహే మహద్యుతిఘరాయ ధీమహి తన్నో ఆదిత్యః ప్రచోదయాత్ पीठस्थितावाहितेभ्यः सर्वाभ्यो देवताभ्यो नमः पादारविन्दयोः सुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देव कृतवत्सल